श्री विश्वनाथाष्टकम्। गङ्गातरङ्गरमणीयजटाकलापम् गौरी निरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिम् भज विश्वनाथम्। वाचामगोचरमनेकगुणस्वरूपम् वागीशविष्णुसुरसेवितपादपद्मम् वामेन विग्रहवरेण कलत्रमन्त्रम् वामेन विग्रहवरेण कलत्रवन्तम् वाराणसीपुरपतिं भज विश्वनाथम्। भूतादिपं भुजगभूषणभूषिताङ्गं व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिं वाराणसीपुरपतिं भज विश्वनाथम्। सीतां सुशोभितकिरीटविराजमानं बाले क्षणानल विशोषितपञ्चबाणं नागादिपारचितबासुरकर्णपूरं वाराणसीपुरपतिं भज विश्वनाथम्। पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं धनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीनां वाराणसीपुरपतिं भज विश्वनाथम्। तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयं नागात्मकं सकलनिष्कलमात्मरूपं वाराणसीपुरपतिं भज विश्वनाथम्। आसां विहाय परिहृत्य पदस्य निन्दां पापे रतिं च सुनिवार्य मनः समाधौ आदाय हृत्कमलमज्जगतं परेशं वाराणसीपुरपतिं भज विश्वनाथम्। रागादिदोषरहितं सृजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायं माधुर्यधैर्यसुभगं सरलाभिरामं वाराणसीपुरपतिं भज विश्वनाथम्। वाराणसीपुरपतेस्तवनं शिवस्य व्याख्यातमस्तकमिदं पठते मनुष्यः विद्यां प्रियं विपुलसौख्यमनन्तकीर्तिं प्राप्य देहनिलये लभते च मोक्षाष्टकपुण्यं यः पठेत्यवसन्निधौ शिवलोकमहाप्नोति शिवेन सह मोदते इति श्रीविश्वनाथाष्टकं सम्पूर्णम्।